पुस्तकं पुस्तकस्य नाम श्रीमद्भगवद्गीता। पुस्तकस्य नाम किम्? पुस्तकस्य नाम श्रीमद्भगवद्गीता। काव्यं काव्यस्य नाम श्रीभार्गवराघवीयं। काव्यस्य नाम किम्? काव्यस्य नाम श्रीभार्गवराघवीयम्। अस्माकं देशस्य नाम किम्? अस्माकं देशस्य नाम भारतम्। देशस्य नाम किम्? देशस्य नाम भारतम्। शिक्षकस्य नाम किम्? शिक्षकस्य नाम विश्वासः। साधु साधु। उदयनः उदयनस्य, सुधीरः सुधीरस्य, गीता गीतायाः, प्रिया प्रियायाः, राजेश्वरी राजेश्वर्याः, श्रीलक्ष्मी श्रीलक्ष्म्याः एवं रूपाणि भवन्ति। वयम् इदानीम् एकम् अभ्यासं कुर्मः। रामः अस्ति, सर्वे रामस्य वदन्ति। रामः रामस्य, कृष्णः कृष्णस्य, प्रमोदस्य, बाबुलालस्य, रामानन्दस्य, रामचरणस्य, राधेश्यामस्य, शिक्षकस्य, लेखकस्य, छात्रस्य, पुस्तकस्य, फलस्य, पुष्पस्य, मन्दिरस्य, नगरस्य, सीतायाः, सीतायाः वदन्तु। सीतायाः, राधायाः, अनितायाः, मालविकायाः, कवितायाः, सुशीलायाः, शबानायाः, पत्रिकायाः, गंगायाः, शारदायाः, भारत्याः, भारत्याः वदन्तु। भारत्याः, नद्याः, लेखन्याः, राख्याः, राखी राख्याः, अङ्गन्याः, रामस्य, रामस्य। बहु समीचीनम्। रामः दशरथस्य पुत्रः। रामः कस्य पुत्रः? रामः दशरथस्य पुत्रः। कृष्णः वसुदेवस्य पुत्रः। कृष्णः कस्य पुत्रः? कृष्णः वसुदेवस्य पुत्रः। रामः सीतायाः पतिः। रामः कस्याः पतिः? रामः सीतायाः पतिः। लक्ष्मणः ऊर्मिलायाः पतिः। लक्ष्मणः कस्याः पतिः? लक्ष्मणः ऊर्मिलायाः पतिः। कृष्णः रुक्मिण्याः पतिः। कृष्णः कस्याः पतिः? कृष्णः रुक्मिण्याः पतिः। वसुदेवः देवकी। वसुदेवः कस्याः पतिः? वसुदेवः देवक्याः पतिः। उत्तमम्। दशरथः पुत्रः रामः। दशरथस्य पुत्रः रामः वदन्तु। दशरथस्य पुत्रः रामः। उत्तमम्। शिवस्य पुत्रः गणेशः।
रघुवंशस्य लेखकः कालिदासः। रघुवंशस्य लेखकः कालिदासः। रामायणस्य लेखकः वाल्मीकिः। महाभारतस्य लेखकः व्यासः। हर्षचरितस्य लेखकः बाणः। कर्णभारस्य लेखकः भासः। उत्तमम् उत्तमम्। सीतायाः पतिः रामः। वदन्तु। सीतायाः पतिः रामः। ऊर्मिलायाः पतिः लक्ष्मणः। सत्यभामा